श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्यतनः श्लोकः एवं विद्यते। समुद्रवसने देवि पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्। समुद्रवसने देवी पर्वतस्तनमण्डले हे विष्णुपत्नी नमः तुभ्यं पादस्पर्शं क्षमस्व मे। एतस्य श्लोकस्य अन्वयं पश्यामः। समुद्रवसने पर्वतस्तनमण्डले हे देवी हे विष्णुपत्नी तुभ्यं नमः मे पादस्पर्शं क्षमस्व। अत्र भूमिदेव्याः प्रार्थना वर्तते। भूदेवी केवलं भूमिः इति अस्माकं भारतीयानां वैदिकपरम्परायां ये सन्ति तेषां भावना केवलं तथा नास्ति। वयं माता इति विष्णोः पत्नी इति भावनया पूजां कुर्मः। सा कीदृशी वर्तते? समुद्रवसना अस्ति भूमिदेवी। समुद्रः एव वसनं यस्याः सा, नाम भूमिदेव्याः अधिकं स्थानं समुद्रेण व्याप्तम् अस्ति अथवा समुद्रजलेन व्याप्तम् अस्ति। स्त्रीणां देहस्य अधिकं भागं वस्त्रैः आवृतं भवेत् इति अत्र सूचना अस्ति। पुनश्च पर्वतस्तनमण्डले भूमिदेव्याः स्तनमण्डलरूपेण सन्ति पर्वताः। स्त्रीणां कृते स्तनद्वयं केवलं सौन्दर्यवर्धकम् इति नास्ति, तत्तु आहारस्थानं भवति। यदा शिशुः जन्म प्राप्नोति तदा स्तन्यं पिबति। यदा शिशुः अत्यन्तलघुरूपेण भवति, किमपि खादितुं भक्षयितुं न शक्नोति, तस्मिन् समये मातुः स्तन्यम् आहाररूपेण भवति। एवमेव यत्र पर्वताः सन्ति तत्र अधिका वृष्टिः भवति, तत्रैव अधिकं धान्यसमृद्धिः भवति इति कारणतः भूमिदेव्याः उपरि विद्यमानाः पर्वतप्रदेशाः ये भवन्ति ते सर्वे आहारस्थानरूपेण विद्यन्ते इति भावः। अतः मातुः आहारस्थानं यदस्ति तथैव अत्र भूमिदेव्याः पर्वतप्रदेशाः स्तनमण्डलम् इति कविना वर्णितः विद्यते। सा विष्णुपत्नी, विष्णुना रक्षिता अस्ति भूमिदेवी, सा विष्णुपत्नी अस्ति। अत्र सर्वत्र समुद्रवसने हे पर्वतस्तनमण्डले देवी विष्णुपत्नी इत्यत्र संबोधनारूपाणि सन्ति। हे भूमिदेवी तुभ्यं नमः, ते नमः, ते प्रणामः। मे पादस्पर्शं क्षमस्व। मे मम पादस्पर्शं प्रतिदिनम् इतस्ततः अटितुं चलितुं गन्तुम् अहं पादस्पर्शं करोमि। गमनसमये पादस्पर्शः भवति, तं पादस्पर्शं कृपया क्षमस्व। त्वं क्षन्तुम् अर्हसि इति प्रार्थना अस्ति। कीदृशी भावना अत्र विद्यते पश्यन्तु। भूमिः केवलं भूभागः इति नास्ति, अस्माकं कृते माता एव अस्ति। मातुः उपरि वयं चलनं कुर्मः। यदा चलामः तदा पादस्पर्शः भवति। तत् पादस्पर्शं क्षमस्व इति वयं क्षमां याचामहे। अत्युत्तमः श्लोकः एषः अस्ति अनुष्टुप् छन्दसि। पुनः एकवारं गायामः। समुद्रवसने देवि पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यं
पादस्पर्शं क्षमस्व मे। एतस्य श्लोकस्य पठनाभ्यासं कुर्वन्तु, कण्ठपाठं च कुर्वन्तु। शुभमस्तु। धन्यवादः।